इति सूत्रम्। शारीरः न अनुपपत्तेश्च इति। शारीरशब्देन जीवः उच्यते। अत्र उपास्यः जीवो न भवति, कुतः अनुपपत्तेः इत्येव। पूर्वेण सूत्रेण ब्रह्मणि विवक्षितानां गुणानाम् उपपत्तिरुक्ता। ब्रह्मणः उपास्यत्वपक्षे उपपत्तयः सन्ति गुणाः, उपास्यगुणाः तत्र उपपद्यन्ते इत्युक्ते व्यावहारिकाः उपपद्यन्ते इत्याशयः। यदि जीवस्य उपास्यत्वं स्यात् तर्हि एतेषां बहूनां गुणानां सर्वकर्मत्व सर्वकामत्वादीनां प्रातिभासिकत्वं वक्तव्यं भवेत्। अतः व्यावहारिकाणां तेषां यदि सम्भवः तर्हि तथैव आदर्तव्यम् इति ब्रह्मणि विवक्षितानां गुणानाम् उपपत्तिरुक्ता। अनेन तु शारीरे तेषाम् अनुपपत्तिरुच्यते। शब्दः अवधारणार्थः। ब्रह्मैव उक्तेन न्यायेन मनोमयत्वादिगुणं न तु शारीरो जीवः मनोमयत्वादिगुणः। यत्कारणं सत्यसङ्कल्पः आकाशात्मा अवाकी अनादरः ज्यायान् पृथिव्याः इति चैवञ्जातीयकाः गुणाः न शारीरे आञ्जस्येन उपपद्यन्ते। आञ्जस्येन इत्युक्ते आर्जवेन इत्यर्थः। अञ्जसा इत्यस्य वेगेन इत्यर्थः। अतः आञ्जस्यं नाम साक्षात् अर्थबोधनं। साक्षादुपस्थितः अर्थः आञ्जस्येन उपस्थितः अर्थः इत्युच्यते। अतः आञ्जस्येन एते गुणाः ब्रह्मण्येव उपपद्यन्ते। जीवे तु वक्तव्यं चेत् कथञ्चित् उपपत्तिर्वक्तव्या। अतः ब्रह्मैव अत्र परिग्राह्यम्। शारीरः इति शरीरे भवः इत्यर्थः इति। बुद्धिपूर्वकम् आरोपं स्वीकृत्य जीवे उपपादनीयाः भवन्ति। अत्र तथा नास्ति इति बुद्धिकृतं लाघवं अस्ति अस्ति तदेव। शारीरः इति शरीरे भवः शारीरः, विग्रहस्तु स एव शरीरे भवः शारीरः इति। ननु ईश्वरोऽपि शरीरे भवति। ईश्वरोऽपि शरीरे भवति इत्युक्ते तत्सृष्ट्वा तदेव अनुप्राविशति इति श्रुत्या ईश्वरस्य अस्माकं शरीरे द्वेधा अनुप्रवेशः उच्यते। एकस्तु तत्सृष्ट्वा तदेव अनुप्राविशति इति श्रुत्या जीवभावेन अनुप्रवेशः, अन्यश्च आत्मनि तिष्ठन् आत्मानम् अन्तरो यमयति इत्यादि अन्तर्यामि ब्राह्मणोक्तरीत्या अन्तर्यामित्वेन अनुप्रवेशः। परमेश्वरस्य अन्तर्यामि भावेनापि अनुप्रवेशः वर्तते, जीवभावेनापि अनुप्रवेशः वर्तते। अनुप्रवेश शब्दार्थः कः इत्युक्ते अभिव्यक्तिमात्रं। नियामकत्वेन अभिव्यक्तः भवति परमेश्वरः इति कृत्वा ईश्वरोऽपि शरीरे भवति इति वक्तुं शक्यते किल इति चेत् सत्यं। शरीरे भवति न तु शरीरे एव भवति। ईश्वरस्तु शरीरे एव अभिव्यक्तः इति न, बहिरपि अभिव्यक्तः। ज्यायान् पृथिव्याः ज्यायान् अन्तरिक्षात् आकाशवत् सर्वगतश्च नित्यः इति च व्यापित्वश्रवणात्। अत्रैव ज्यायान् पृथिव्याः ज्यायान् अन्तरिक्षात् इति अन्यत्र वर्तते, अत्रापि वर्तते। अन्तर्यामि ब्राह्मणेपि सर्वनियामकत्वमुक्तम्। एवञ्च सर्वत्र अनुप्रविश्य नियामकत्वं तस्य वर्तते इति कृत्वा शरीरे एव भवति इति वक्तुं न शक्यते, सर्वत्र भवति। जीवः अपि सर्वत्र भवति, किन्तु आध्यात्मिकतादात्म्यसम्बन्धेन अत्रैव भवति इति। तदेव तेन अभिप्रायेण जीवस्तु शरीरे एव भवति इत्युच्यते। जीवस्तु सर्वत्र भवति, तथापि आध्यात्मिकतादात्म्येन विशेषाभिव्यक्तिः शरीरे एव अस्ति तस्य तु व्यापारस्तु शरीरे, शरीरमादाय एव। शरीर अनवच्छेदेन तस्य व्यापारो नास्ति जीवस्य इति कृत्वा जीवः शरीरे एव भवति। इदं सर्वं किमर्थम् उक्तम् इत्युक्ते शारीरशब्देन जीवः विवक्षितः इत्येतदर्थम्। शारीरः इति सूत्रे जीवपरशब्दः। एतदादाय एव अस्माभिः शारीरकमीमांसा इत्यस्य अर्थो वर्णितः। सूत्रकारैः दत्तं नाम तत् इति सम्प्रदायप्रसिद्ध्या गृहीतमस्ति। एतेषां सूत्राणां शारीरकमीमांसा सूत्रम् इति अनादिकालात्, तत्र अनादिकालात् नाम सूत्रकाराणां व्यवहारम् आरभ्य तस्य प्रसिद्धिरस्ति। अतः परे किं कुर्वन्ति, शरीरे भवः शारीरः इति परमात्मानं स्वीकृत्य
योजयन्ति। अस्माकं तु तथा क्लेशो नास्ति। शरीरे भवशारीरः जीवः एव, जीवस्यैव मीमांसा इयं। जीवस्य कथम् इयं मीमांसा भवति इत्युक्ते जीवस्यैव स्वरूपं परमात्मा इति कृत्वा जीवस्य पारमार्थिकं स्वरूपं निर्णेतुम् इयं मीमांसा इति कृत्वा शारीरकमीमांसा आत्मस्वरूपमीमांसा इत्यभिप्रायेण अस्माभिः सम्यक् योजयितुं शक्यते। परेषां तत्र क्लेशो भवति इति मया पूर्वमेव उक्तम्। तत् तथैव यतः सूत्रकारैः अनेकत्र शारीरश्चोभयेऽपि हि भेदेन इनमधीयते इत्यादि अनेकेषु सूत्रेषु शारीरशब्दः जीवपरतया प्रयुक्तः। अत्रापि जीवव्यावृत्त्यर्थमेव इदं सूत्रम्। तस्मात् शारीरशब्देन अत्र जीव एव स्वीकर्तव्यः इत्यत्र कस्यापि मतभेदो न भवति। तस्मात् शारीरकमीमांसा इति पदमपि अस्माकं रीत्या सम्यक् योजयितुं शक्यते इति विशेषः। जीवस्तु शरीरे एव भवति। नामकरणमात्रेणापि जीवब्रह्मैक्यं बोधितं सूचितं बोधितं नाम सूचितं तदेव। जीवस्तु शरीरे एव भवति, तस्य भोगाधिष्ठानात् शरीरात् अन्यत्र वृत्त्यभावात्। भोगाधिष्ठानं यत् शरीरं भोगा अवच्छेदकम् इत्यर्थः। भोगायतनं यत् शरीरं ततः अन्यत्र तस्य वृत्तिर्नास्ति इत्युक्ते तस्य व्यापारो नास्ति। शरीरमादाय एव सः स्वीयं व्यापारं कर्तुं प्रभवति इति शारीरशब्देन जीव एव उच्यते। तद्व्यावृत्त्यर्थमेव इदं सूत्रम्। अग्रेपि तदर्थमेव सूत्रं कर्मकर्तृव्यपदेशाच्च इतश्च न शारीरो मनोमयत्वादिगुणः यस्मात् कर्मकर्तृव्यपदेशो भवति। एतम् इतः प्रेत्य अभिसंभविता अस्मि इति। एतम् अभिसंभविता अस्मि इतः प्रेत्य एतमेव अभिसंभविता अस्मि। अहम् अभिसंभविता अस्मि कम् एतम् इति। एतत् शब्दोक्तः पदार्थः उपास्यः तस्य स्वरूपं प्राप्स्यामि अहं च प्राप्ता तच्च स्वरूपं प्राप्यम् इत्येवम् उपासकः कर्तृत्वेन उपास्यं कर्मत्वेन च व्यपदिश्यते। एतमिति प्रकृतं मनोमयत्वादिगुणम् उपास्यम् आत्मानं कर्मत्वेन प्राप्यत्वेन व्यपदिशति श्रुतिः। अभिसंभविता अस्मि इति शारीरम् उपासकं कर्तृत्वेन प्रापकत्वेन अभिसंभविता अस्मि इति प्राप्ता अस्मि इत्यर्थः। न च सत्यां गतौ एकस्य कर्मकर्तृव्यपदेशो युक्तः। तथा उपास्य उपासकभावोऽपि भेदाधिष्ठान एव, भेदं विना न घटते। तस्मादपि न शारीरो मनोमयत्वादि विशिष्टः इति भाष्यम्। एवञ्च किं लभ्यते अनेन इत्युक्ते अत्र यदि जीवस्यैव उपास्यत्वं स्यात् तर्हि उपास्य उपासकभेदः कथम्? उपासकोऽपि जीवः उपास्योऽपि स एव इत्युच्यमाने एकस्मिन्नेव कथञ्चित् औपाधिकं भेदं प्रकल्प्य उपास्य उपासकभावः व्यवहर्तव्यो भवति। तन्न शक्यते इति न, परन्तु सत्यां गतौ एतन्न कर्तव्यम् इति तावदेव भाष्यकारैरुक्तम्। कुत्रचित् जीवस्यैव उपास्यत्वं वक्तव्यं भवेत्, तत्र तथा अस्तु। अत्र तु परमेश्वरस्य उपास्यत्वं वक्तुं शक्यते। तस्मात् औपाधिकभेदमादाय कथञ्चित् निर्वाहः न कर्तव्यः अस्ति इति। अत्रापि प्रष्टुं शक्यते अस्माभिः, जीवपरमेश्वरयोरपि भेदः औपाधिक एव किल, को विशेषः? इदानीं जीवस्य स्वस्मिन्नेव कञ्चन औपाधिकभेदं पुरस्कृत्य प्रकल्प्य उपासनं क्रियतां वा अथवा परमेश्वरस्य उपासनं क्रियतां वा, उभयथापि परमेश्वरजीवयोरपि भेदः औपाधिक एव, को विशेषः इति प्रष्टुं शक्यते। तत्र वक्तव्यम् अस्ति विशेषः। यतः परमेश्वरस्य जीवस्य च औपाधिक एव भेदः, तथापि सः उपाधिः अनादिसिद्धः उपाधिः, मायाकृतः अयं भेदो वर्तते इति कृत्वा सः स्वाभाविकः इत्युच्यते। यद्यपि औपाधिकः तथापि अनादित्वात् स्वाभाविकत्वं वर्तते। अनादित्वात् अस्माभिः इदानीं कल्पनीयः नास्ति भेदः। जीवपरमेश्वरयोर्भेदस्य अनाद्युपाधिकृतत्वात् अनादित्वं वर्तते। तस्मात् अनादिकालात् सिद्धभेदः अनयोर्वर्तते इति कृत्वा इदानीं प्रकल्पनीयं नास्ति। यद्यत्र जीव एव उपास्य स्यात्
तर्हि स्वस्मिन्नेव उपास्य उपासकभेदः इदानीं प्रकल्पनीयः इति कृत्वा वैलक्षण्यमस्ति। अतः यद्यपि उभयोरपि भेदः परमेश्वरस्यापि जीवेन सह जीवात् भेदः औपाधिक एव, तथापि अस्ति विशेषः इति कृत्वा अनादिसिद्धत्वादेव इदानीं प्रकल्पनीयत्वाभावात् स एव अत्र उपास्यः इति निर्णयितुं शक्यते इति सूत्राभिप्रायः। अन्यः जीवः उपास्यः इत्युच्यते चेत् कर्मकर्तृविरोधो न भवति, एवं खलु? तथा कुतः वक्तुं न शक्यते? एवम्, अत एव मया उक्तम् एतत् सूत्रबलादेव ज्ञायते पूर्वपक्षिणाम् आशयस्तु स्वस्यैव उपास्यत्वम् इत्येव पूर्वपक्षिणाम् अभिप्रेतम् इति। एतत्तु स्पष्टं, परन्तु भवदुक्तरीत्या प्रष्टुं शक्यते पूर्वपक्षी एव एवं किमर्थं न वदेत् इति। अन्यस्य जीवस्य उपास्यत्वं वक्तुं शक्यते किल? यथा तत्र अन्तस्तद्धर्मोपदेशात् इत्यधिकरणे आदित्यान्तर्वर्ती कश्चित् पुरुषः उपास्यः, सः कः इत्युक्ते अहमेव न, किन्तु आदित्याभिमानिनी देवता इति पूर्वपक्षः कृतः, सः अन्यो जीवः। अत्रापि जीवस्यैव उपास्यत्वम् इति पूर्वपक्षः कृतः, परन्तु सः अन्यः जीवः स्वीकृतः। तद्वदेव अत्रापि कश्चित् अन्यः जीवः उपास्यः इति किमर्थं न पूर्वपक्षीकृतम् इति शङ्का भवति। तदा वक्तव्यं विनिगमनाविरहादित्येव, कः अन्यः अत्र उपास्यः, कः अन्यः इति निर्णयितुं न शक्यते। तत्र तु आदित्यान्तर्वर्तित्वम् उक्तमिति कृत्वा आदित्यगोलकम् आदित्यायतनत्वम् आयतननिर्देशो वर्तते इति कृत्वा आदित्यान्तर्वर्ती देवता इत्युक्ते आदित्यस्य नियामिका अभिमानी देवता इति वक्तुं शक्यते, सः जीव एव। एवञ्च तत्र कः जीवः परिग्राह्यः उपास्यत्वेन इत्यत्र नियामकं वर्तते, अत्र किमपि नियामकं न पश्यामः। यदि जीवः उपास्यः इत्युक्ते कः उपास्यः, कः जीवः इत्यत्र किमपि नियामकं नास्ति एकम्। तस्मात् यः कश्चन अन्यो जीवः अत्र उपास्यः इति पूर्वपक्षिणाम् अभिप्रायो नास्ति, एकः विषयः। अन्यश्च विषयः इदञ्च अहङ्ग्रहोपासनं वर्तते। अहङ्ग्रहोपासनम् इति कृत्वा अहम् इति ग्राह्यो भवति। तर्हि अहम् इति ग्रहीतुं योग्यः कश्चित् पदार्थः अत्र उपास्यः इति युज्यते। इदानीं अहम् इति ग्रहीतुं योग्यः स्वात्मा भवति अथवा परमात्मा भवति। परमात्मा चेत् अहम् इति ग्रहीतुं योग्यः। वस्तुतः अभेदात् आत्मेत्येव तु उपगच्छन्ति ग्राहयन्ति च इति सूत्रं वर्तते अग्रे चतुर्थाध्याये। तर्हि अहङ्ग्रहोपासनस्थले अहम् इति ग्रहणं कर्तव्यम्। अहम् इति गृह्यमाणः पदार्थः कः इत्येव विचारणीयं। तच्च स्वात्मै, यदि परमात्मा न तर्हि स्वात्मैव इत्येव पर्यवस्यति इति कृत्वा स्वस्यैव उपास्यत्वं पूर्वपक्षीकृतम् इति वक्तुं द्वितीया युक्तिः। तृतीया च युक्तिः अत्र तत्कृतन्यायेन इदम् उपासनं प्रवर्तमानं वर्तते। इदं मया पूर्वमेव वक्तव्यमिति चिन्तितं। विवक्षितगुणोपपत्तेश्च इति सूत्रेपि विवक्षितशब्देन इदं स्वारस्यं अत्र उद्दिष्टमस्ति। विवक्षितपदग्रहणेन विवक्षिताः ये गुणाः, तत्र काचन विवक्षा कर्तव्या। विवक्षिता नाम उपादेयाः गुणाः इति भाष्यकारैः अर्थः उक्तः। तत्र उपादेयत्वं किम् इत्युक्ते पश्यन्तु, इदम् उपासनं तत्कर्तुन्यायेन विहितमस्ति, तत्कर्तुन्यायं पुरस्कृत्य विहितं। तर्हि ते गुणाः, उपास्यगुणाः तादृशाः ग्राह्याः ये स्ववृत्तितया काम्याः भवन्ति। पश्यन्तु, यादृशरूपेण अहं मां चिन्तयामि तादृशगुणविशिष्टो भविष्यामि इति किल उच्यते। तर्हि इदानीं मनोमयत्वादिशब्दैः तादृशो गुणः अवश्यं वक्तव्यः, यः इदानीं न विद्यते, पश्चाच्च स्ववृत्तितया प्राप्तुम् इष्यमाणः भवति। एतद्वयं चिन्तनीयं। पश्यतु, मनोमयत्वादिविशिष्टः अहं भविष्यामि अथवा अहं भविष्यामि, अहम् एवं भूयासम् इति चिन्तयितुं कथं शक्यते? यथा मनोमयत्वादिविशिष्टः इदानीमेव अस्मि, इदानीमेव मनोमयत्वविशिष्टः अस्मि पूर्वपक्षोक्तरीत्या। यदा जीवलिङ्गमित्युच्यते तर्हि जीवलिङ्गभूतं यद् मनोमयत्वं, यच्च प्राणशरीरत्वं तदिदानीमेव मम अस्ति, तदिदानीं प्राप्तव्यं नास्ति। तस्मात् सर्वात्मकत्वप्रयुक्तं यद् मनोमयत्वं
सर्वात्मकत्वप्रयुक्तं यत् प्राणशरीरत्वं तच्च इदानीम् अविद्यमानमिति कृत्वा काङ्क्षितं भवति। एवञ्च इच्छया विषयीकर्तुं योग्यम्, अत एव इदानीम् अविद्यमानं च किञ्चित् धर्मविशेषं पुरस्कृत्य इदम् उपासनं प्रवर्तते इति अवश्यं वक्तव्यम्। सिद्धे नेच्छा इति न्यायेन सिद्धेषु धर्मेषु इदानीं तथा प्राप्स्यामि इति इच्छा न भवति। तस्मात् इदानीम् असिद्धा एव गुणाः अत्र उपास्याः भवन्ति इति स्पष्टं ज्ञायते। इदं पूर्वमेव वक्तव्यमासीत्, प्रसङ्गात् इदानीम् उक्तम्। एवञ्च विवक्षितगुणाः इत्यनेन इदमपि सूचितं, तत्कर्तुन्यायेन प्राप्तुं योग्याः, तत्कर्तुन्यायेन इदम् उपासनं प्रवर्तितमिति कृत्वा तेन रूपेण प्राप्तुं योग्याः गुणाः अत्र लक्षणया वा अत्र एतैः शब्दैः उपस्थापनीयाः अवश्यं भवन्ति इति ज्ञायते। मनोमयः इत्यादि शब्दाः भवन्ति, परन्तु तस्य यथाश्रुतार्थं परित्यज्य सर्वात्मकत्वप्रयुक्तं मनोमयत्वं, सर्वात्मकत्वप्रयुक्तं प्राणशरीरत्वम् इति व्याख्येयं भवति। अन्यथा तत्कर्तुन्यायानुपपत्ते इति। अस्तु, एवञ्च किं जातम् इत्युक्ते अत्र ब्रह्मैव उपास्यं, ब्रह्मणि प्रसिद्धत्वेन एते उपात्ताः एते गुणाः। तर्हि तथा च किं भवति, पूर्वपक्षसिद्धान्तयोर्भेदः कः? एतादृशमनोमयत्वप्राणशरीरत्वादि गुणविशिष्टं यद् ब्रह्म तदहमस्मि इति चिन्तनीयमिति सिद्धान्ते। पूर्वपक्षे किं भवति, एतादृशमनोमयत्वादि गुणविशिष्टः जीवः अहमस्मि इत्युक्ते जैवेन रूपेण प्रथमतः मनोमयत्वादिकं स्वीकृत्य इतोपि स्पष्टतया वक्तव्यं चेत् जीवत्वं धर्मितावच्छेदिकीकृत्य मनोमयत्वादिप्रकारेण एतान् गुणान् जीवे सम्पाद्य तादृशः अहमस्मि इति चिन्तनीयं पूर्वपक्षे। सिद्धान्ते तु ब्राह्मेण रूपेण ब्रह्मत्वेन रूपेण एते ब्रह्मणि एतान् गुणान् सम्पाद्य तादृशं ब्रह्मैव अहमस्मि इति चिन्तनीयमिति सिद्धान्ते फलभेदो भविष्यति। तथा च कर्मकर्तृव्यपदेशः सम्यक् घटते इति। एतादृश मनोमयत्वादि प्राणशरीरत्व सर्वात्मकत्वादि गुणविशिष्टः सर्वगन्धः सर्वरसः इत्यादि गुणविशिष्टः यः परमात्मा तम् अहं प्राप्ता अस्मि, तस्यैव स्वरूपम् अहं प्राप्नुवन्नस्मि अनेन उपासनेन इति यस्य स्याद् अद्धा न विचिकित्सास्ति सः कृतं कुर्वीत इति किल वाक्ययोजना। अद्धा इदानीं मनोमयत्वम् इति शब्दस्य कः अर्थः अन्ततः आगतः? मनोमयत्वम् इत्यस्य मनोमयत्वम् इत्येव अर्थः, परन्तु सर्वात्मकत्वप्रयुक्तं मनोमयत्वम् अत्र विवक्षणीयमिति, न तु करणकरणिभावेन मनोमयत्वम्। किमर्थं तत् पृथक् वक्तव्यं? सर्वकामः सत्यसङ्कल्पः सर्वात्मकत्वम् अन्येन शब्देन नोक्तं वा? उक्तं, परन्तु मनोमयः इति शब्देन उच्यमानं मनोमयत्वं पूर्वपक्षरीत्या कीदृशं? करणकरणिभावसम्बन्धेन मनोमयत्वं नाम सर्वात्मकत्वापेक्षया व्याप्यधर्मः मनोमयत्वम् इति स्वीकृत्य तत्र योजितम्। तथा न व्याप्यव्यापकभावः इत्यपि न। पश्यतु, मनोमयः इत्यस्य मनः करणकः इत्यर्थः पूर्वपक्षे, सिद्धान्ते मनः करणकः इति न। आध्यासिकतादात्म्यसम्बन्धेन मनोविशिष्टः इत्यर्थः। एवम् अवगतं। अयं भेदः महान् भेदः वर्तते। आध्यात्मिकतादात्म्यसम्बन्धेन मनोविशिष्टः परमात्मापि भवति, अस्मदीय मनोविशिष्टः। आध्यासिकतादात्म्यसम्बन्धेन अस्मदीय मनोविशिष्टः परमात्मापि भवति। तदेव इति कृत्वा तथा तत्रापि तदेव इति कृत्वा सः परमात्मा अत्र तादृशः परमात्मा अत्र उपास्यः इति सिद्धान्तो भविष्यति इति। आचार्य, तद् सः भेदः उक्तः खलु, परमात्मनि अनादिकालात् विद्या तत्र उपाधिः अस्ति इति कृत्वा जीवात्मा एवं परमात्मनोः मध्ये भेदः अस्ति इति। उपाधिकार्यमेव खलु सर्वम् इदानीं यदि यत् कल्पनीयं जीवात्मनि, तर्हि परम्परागत तस्य अनादिकालात् अत्रापि खलु सः उपाधिः अस्त्येव, तर्हि भेदः पुनः न आगतः। तथा न जीवपरमात्मनोर्भेदः मया किमुक्तं, जीवपरमात्मनोर्भेदोऽपि औपाधिकः। जीवस्य स्वस्मिन्नेव उपास्यत्व उपासकत्व कल्पनकृतभेदोऽपि औपाधिक एव।
जीव एव उपास्यः इति यदि अत्र उच्यते तर्हि स्वस्मिन्नेव उपास्य उपासकभावः उपाधिना कल्पनीयो भवति। परमेश्वरः उपास्यः इत्युक्तेपि उपास्य उपासकभेदः औपाधिक एव, को भेदः इति प्रश्नः। समानम् आगतं तर्हि तत्र समानमागतं समाधानं मया किम् उक्तम्, उभयोरपि औपाधिकभेदत्वं तुल्यं च भेदः तुल्यश्चेदपि एकस्तु अनादि उपाधिसिद्धः औपाधिकभेदः, अन्यत्तु इदानीं कल्पनीयः औपाधिकभेदः। स्पष्टं खलु इदं समाधानं, पुनः किमर्थं पृच्छति? अग्रे गच्छामि अन्यान् पृच्छन्तु, अन्ये अवश्यं बोधयिष्यन्ति त्वां। शब्दविशेषात् इति अग्रिमं सूत्रम्। इतश्च शरीरादन्यो मनोमयत्वादिगुणः जीवः, मनोमयत्वादिगुणः परमात्मा। शारीरादन्यः जीवापेक्षया अन्य एव अत्र जीवः अत्र न परिग्राह्यः, किन्तु अनाद्युपाधिकल्पितभेदवान् परमात्मा एव अत्र ग्राह्यः, मनोमयत्वादिगुणः। यस्मात् शब्दविशेषो भवति समानप्रकरणे श्रुत्यन्तरे। श्रुत्यन्तरं नाम शतपथब्राह्मणवाक्यम् उदाहृतं। यथा व्रीहिर्वा यवो वा श्यामाको वा श्यामाकतण्डुलो वा एवम् अयम् अन्तरात्मन् पुरुषो हिरण्मयः इत्यस्ति। अत्र पश्यन्तु, समानं प्रकरणमिदं इत्युक्ते अत्र समानं वाक्यं वर्तते। अत्र व्रीहेर्वा अनीयान् व्रीहेर्वा यवाद्वा श्यामाकाद्वा श्यामाकतण्डुलाद्वा इति अत्रत्यं वाक्यं, तत् तुल्यं वाक्यं तत्र दृश्यते। समानम् अत्र प्रतिविज्ञा भवति। यथा व्रीहेर् ब्राह्मणे शाण्डिल्यविद्याप्रकरणे शतपथब्राह्मणे शाण्डिल्यविद्याप्रकरणं, तत्र व्रीहिर्वा यवो वा समानानुभूतिकं, प्रायेण विभक्ति वैपरीत्यं वर्तते यद्यपि, परन्तु व्रीहिर्वा यवो वा श्यामागो वा यथा वर्तते तथा इति योजनीयम्। पञ्चमी एवं वैलक्षण्यमस्तु। अथापि एतावत् प्रतिविज्ञा वर्तते खलु। व्रीहिर् अर्थस्तु अर्थतः प्रतिविज्ञा वर्तते। व्रीहिर्वा यवो वा श्यामागो वा श्यामाकतण्डुलो वा एवम् अयम् इत्यस्ति। अर्थस्तु समानः, अर्थः समानः। तत्र अनीयस्तु बोधनं तु समानम्। तदेव तस्मात् प्रतिविज्ञा भवति। तत्र च किं भवति, अन्तरात्मन् पुरुषो हिरण्मयः इति। अन्तरात्मनि इति लुप्तसप्तम्यन्तं पदमिदं। तर्हि अन्तरात्मनि पुरुषो हिरण्मयः इति वर्तते। तस्मात् तत्र भेदव्यपदेशः स्पष्टः। शब्दविशेषः तत्र अस्ति इति कृत्वा अन्तरात्मन् पुरुषो हिरण्मयः, अन्तरात्मनि पुरुषः। अन्तरात्मनि इति शब्देन जीवः गृह्यते, पुरुषशब्देन हिरण्मयः पुरुषः इत्यनेन परमात्मा गृह्यते। तथा च जीवे नियामकत्वेन स्थितः अन्तर्यामी परमात्मा अत्र उपास्यः इति स्पष्टं तत्र भेदनिर्देशेन गम्यते इति कृत्वा तदेव अत्रापि समानप्रकरणमिति कृत्वा अत्रापि तथैव ग्राह्यम् इति युक्त्यन्तरमुक्तं शब्दविशेषादित्यनेन। पश्यतु, शारीरस्य आत्मनः यः शब्दो अभिधायकः सप्तम्यन्तः अन्तरात्मन् इति। तस्मात् विशिष्टः अन्यः प्रथमान्तः पुरुषशब्दः मनोमयत्वादिविशिष्टस्य आत्मनः अभिधायकः इत्यस्ति। तस्मात् तयोर्भेदः अधिगम्यते। इत्युक्ते अत्र जीवपरमात्मनोर्भेदः अधिगम्यते इति विचारो न। जीवः परमात्मा च भिन्नो वा इत्यत्र विचारो न। अत्र मनोमयत्वादिगुणविशिष्टः अन्य एव परमात्मा एव उपास्यः, न तु स्वस्मिन्नेव कृत्रिमं भेदं प्रकल्प्य इदानीं स्वस्यैव उपास्य उपासकभावः कल्पनीयः इति तु न इति तत्र समानप्रकरणे निर्णीतमिति कृत्वा तदत्र प्रतिविज्ञायते। तस्मात् अत्रापि तथैव अवगन्तव्यम् इति सूत्रार्थः। प्रायेण इदमेव स्मृतिमादाय पुनः समर्थ्यते। स्मृतेश्च अग्रिमं सूत्रं। स्मृतिश्च शारीरपरमात्मनोर्भेदं दर्शयति। ईश्वरः सर्वभूतानां हृदयेषु अर्जुन तिष्ठति, भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया इत्याद्या इति। अत्रापि इत्थमेव चिन्तनीयम्। स्मृतिश्च शारीरपरमात्मनोर्भेदं दर्शयति इति भाष्यकारैः उक्तम्। अत्रापि पूर्वोक्तरीत्या शारीरपरमात्मनोर्भेदविचारो वा भेदो वा इति विचारो न इदानीम्। तयोः औपाधिकभेदस्तु क्लुप्तः। तर्हि भेददर्शनं किं सूचयति अत्र इत्युक्ते अत्रापि स्मृतौ ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति इत्यादिनापि हृद्देशे विद्यमानत्वेन उपास्य परमात्मा अत्र निर्दिश्यते।
ईश्वर सर्वभूतानाम् इत्यादि श्रुत्या अत्रापि हृदि स्थितं मनः इति कृत्वा मनोमयत्वादिगुणकः परमात्मा अत्र कल्पयितुं शक्यते। तदभिप्रायेण अत्र ईश्वर सर्वभूतानाम् इत्यादि स्मृत्यापि हृद्देशे विद्यमानस्य परमात्मनः उपास्यत्वं श्रुतम्, अत्रापि तद्वदेव ग्राह्यम् इत्यत्र इदमपि गमकं भवति इति अभिप्रायेण स्मृतिरुदाहृता। इदानीम् अद्वैतपक्षतः अद्वैतसिद्धान्तं मनसि निधाय कश्चित् पूर्वपक्षी प्रसङ्गात् शङ्कते। अत्राह कः पुनरयं शारीरो नाम परमात्मनः अन्यः यः प्रतिषिध्यते अनुपपत्तेस्तु न शारीरः इत्यादिना इति। शारीरो नाम कः परमात्मनः अन्यः वर्तते, अद्वैतसिद्धान्तः खलु अस्माकं श्रुत्या उपस्थापितः अद्वैतसिद्धान्तः खलु वर्तते, तद्विपरीतः किमिदमुच्यते इति प्रश्नः। इत्युक्ते मया पृष्टरीत्या जीवपरमात्मनोरपि भेदः औपाधिक एव किल, तर्हि इदानीं जीवस्यैव उपास्यत्वं भवतु, इयमेव शङ्का मया पूर्वमेव उत्थाप्य परिहृता। तदेव अत्र उच्यते। अत्र परमात्मा वा उपास्यतां जीव एव वा उपास्यतां भयथापि औपाधिक एव किल भेदः इति। कः पुनरयं शारीरो नाम परमात्मनः अन्यः यः प्रतिषिध्यते अनुपपत्तेस्तु न शारीरः इत्यादिना सोऽपि वस्तुतः अन्यो न भवति किल इति। श्रुतिस्तु नान्योतोऽस्ति द्रष्टा नान्योतोऽस्ति श्रोता इत्येवं जातीयका परमात्मनः अन्यमात्मानं वारयति, वस्तुतो भेदं वारयति। तथा स्मृतिरपि क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत इत्येवं जातीयका इति। तर्हि किं जातं, परमात्मनोऽपि भेदः जीवस्य सकाशात् औपाधिक एव वक्तव्यः न तु वास्तविकः। तर्हि औपाधिकभेदं प्रकल्प्य जीव एव उपास्यताम् इति चेत् अत्रोच्यते सत्यमेव एतत् पर एव आत्मा देहेन्द्रियमनोबुद्ध्यादिभिः परिच्छिद्यमानः बालैः शारीरः इत्युपचर्यते। जातीयक इत्यस्य कः अर्थः? एवंविध इत्यर्थः। एवंविध इत्यर्थे एवं जातीयक इति एतत् सदृश सत्यमेव एतत् भवता उक्तम् अद्वैतं परमार्थतः इति यदुक्तं तत् सत्यमेव। पर एव आत्मा देहेन्द्रियमनोबुद्ध्यादिभिः परिच्छिद्यमानो बालैः शारीर इत्युपचर्यते। यथा घटकरकाद्युपाधिवशादपरिच्छिन्नमपि नभः परिच्छिन्नवदवभासते तद्वत् तदपेक्षया च कर्मकर्तृत्वादिभेदव्यवहारो न विरुध्यते। प्राक् तत्त्वमसि इत्यात्मैकत्वोपदेशग्रहणात् यद्यपि परमात्मा एव घटकरकाद्युपाधिवशात् परिच्छिन्नः जीवः इति व्यवह्रियते, तथापि अयं व्यवहारस्तु इदानीन्तनो नास्ति, अनादिसिद्धो वर्तते इति कृत्वा तम् औपाधिकं भेदम् अभिलक्ष्यैव कर्मकर्तृव्यवहारः कर्तव्यः इति। तदपेक्षया च कर्मत्वकर्तृत्वादिव्यवहारो न विरुध्यते। अनादिसिद्धं भेदमादाय औपाधिकं भेदमादाय परमात्मा उपास्यः जीवः उपासकः इत्येवं कर्मकर्तृव्यवहारो न विरुध्यते। कदा प्राक् तत्त्वमसि इत्यात्मैकत्वोपदेशग्रहणात् आत्मैकत्वोपदेशः श्रुतौ वर्तते, तद् यावत्पर्यन्तं न अवगतं नाम साक्षात्काररूपं ज्ञानं नोत्पन्नं तावत्पर्यन्तम् इदं सर्वं घटते एव। गृहीते तु आत्मैकत्वे बन्धमोक्षादि सर्वव्यवहारपरिसमाप्तिरेव स्यात्। बन्धमोक्षादिव्यवहारस्य तावत्पर्यन्तमेव स्थितिः, उपासनादिव्यवहारोऽपि तावत्पर्यन्तमेव इति उपासनावाक्येषु एतादृशः कर्मकर्तृव्यवहारः पुरस्कर्तुं शक्यते इति जातम्। अग्रे अर्भकौकस्त्वात् तद्व्यपदेशाच्च नेति चेत् न निचाय्यत्वादेवं व्योमवच्च दीर्घं सूत्रम्। अर्भकौकस्त्वात् तद्व्यपदेशाच्च न इति चेत् पर्यन्तं पूर्वपक्षः, न निचाय्यत्वात् एवं व्योमवच्च अर्थं वर्णयति। अर्भकम् इत्यस्य अल्पम् इत्यर्थः। अर्भकम् ओकः नीडम्, यस्य तद् अर्भकौकत्वम् अल्पनीडकत्वम् अल्पायतनत्वम् इत्यादि
इत्यादि अर्थः लभ्यते। अर्भकम् अल्पम् ओकः नीडं यस्य तत् एष मे आत्मा अन्तर्हृदये इति परिच्छिन्नायतनत्वम् इत्यर्थः। एष मे आत्मा अन्तर्हृदये इति परिच्छिन्नायतनत्वम् अत्र श्रुतम्। अस्यां श्रुतौ वाक्यशेषे उपास्यगुणाः यदा निर्दिश्यन्ते तदा परिच्छिन्नम् आयतनं श्रुतमस्ति। एष मे आत्मा अन्तर्हृदये इति परिच्छिन्नायतनत्वात् अर्भकौकस्त्वात् इत्यस्य व्याख्यानं जातम्। अनन्तरं तद्व्यपदेशाच्च इति सूत्रे अस्ति। तदपि उच्यते स्वशब्देन च अनीयान् व्रीहेर्वा यवाद्वा इति अनीयस्तु व्यपदेशात् शारीर एव आत्मा शारीर एव आराग्रमात्रो जीवः इह उपदिश्यते न सर्वगतः परमात्मा इति यदुक्तं तत्परिहर्तव्यम् इति। अत्र श्रुतौ केचन गुणाः जीवे योजयितुं योग्याः गुणाः निर्दिष्टाः वर्तन्ते। तत्र वस्तुगत्या एक एव गुणः इदानीं परामृष्टः, सः परिच्छिन्नायतनत्वनिर्देशेन अर्थात् लभ्यते, अनीयान् व्रीहेः इति निर्देशेन साक्षादेव लभ्यते इति द्वयम् उदाहृतम्। अर्भकौकस्त्वात् तद्व्यपदेशाच्च इति अंशद्वयेन। एषम आत्मा अन्तर्हृदये इति परिच्छिन्नायतनत्वनिर्देशात् तस्य परिच्छिन्नत्वं सूच्यते। एवमेव अनीयान् व्रीहेः इत्यनेन साक्षादेव अल्पपरिमाणवत्वम् उपदिश्यते इत्येवं तद्व्यपदेशात् अर्भकौकस्त्वेन सूचितत्वाच्च अयम् अत्र परिच्छिन्नपदार्थः कश्चित् उपास्यत्वेन लभ्यते। स च जीव एव भवति न तु सर्वगतः परमात्मा इति यत् पूर्वपक्षिणा उक्तं तत् परिहर्तव्यम्। अत्र उच्यते नायं दोषः न तावत् परिच्छिन्नदेशस्य सर्वगतत्वव्यपदेशः कथमप्युपपद्यते, सर्वगतस्य तु सर्वदेशेषु विद्यमानत्वात् परिच्छिन्न देशव्यपदेशोऽपि कयाचिदपेक्षया सम्भवति इति। इयम् एका युक्तिः तात्पर्यनिर्णायिका इदानीं भाष्यकारैः उपन्यस्यते। पश्यन्तु, अत्र उपास्यगुणान् कांश्चन गुणान् पश्यामश्चेत् परमात्मा इति भाति, कांश्चन गुणान् पश्यामश्चेत् जीव इति भाति। तर्हि किं ग्राह्यम् इत्युक्ते परमात्मनः ग्रहणे जीवधर्माः परमात्मपरतया नेयाः, परिच्छिन्नायतनत्वादिकं परमात्मपरतया नेयम्। जीवस्य ग्रहणे तु परिच्छिन्नायतनत्वं तत्र सम्यक् सम्भवति, परन्तु परमात्मगुणाः सर्वगतत्वादयः केचन उपदिष्टाः ते अत्र नेयाः भवन्ति। यतः द्वयमपि श्रुतम्, अनीयान् व्रीहेः इत्यपि श्रुतं, ज्यायान् पृथिव्याः इत्यपि श्रुतं, परस्परविरुद्धं श्रुतं। पूर्वपक्षिणा किमुक्तं, यदा परस्परविरुद्धं द्वयं श्रूयते तदा विनिगमनाविरहेण प्रथमश्रुतं ग्राह्यम् इत्युक्तं स्मर्यतां। पूर्वपक्षे अस्ति इदम्, अनीयान् व्रीहेः इत्यस्ति, अनेन परिच्छिन्नत्वम् उक्तं, ज्यायान् पृथिव्याः इत्यस्ति, अनेन व्यापकत्वम् उक्तं। तर्हि किं ग्राह्यम् इत्युक्ते प्रथमश्रुतत्वात् अनीयान् व्रीहेः इत्येतदेव ग्राह्यम् इति पूर्वपक्षिणा उक्तं। कुतः? विनिगमनाविरहादिति। तर्हि विनिगमकं प्रदर्शनीयं सिद्धान्तिना, तदेव विनिगमकं भाष्यकारैः इदानीं प्रदर्श्यते। तत्र परिच्छिन्नस्य पदार्थस्य सर्वगतत्वकल्पनापेक्षया सर्वगतस्य पदार्थस्य परिच्छिन्नत्वकल्पनम् उचितम् इति। तत् कथम् इत्युक्ते लोके तथैव व्यवहारो भवति इति उच्यते। परिच्छिन्नः कश्चित् पदार्थः सर्वगतः इति नोच्यते, परन्तु अपरिच्छिन्नः पदार्थः कयाचिदपेक्षया सर्वगतः पदार्थः सर्वगतत्वादेव क्वचित् वर्तते इति व्यवहर्तुं किञ्चित् सौकर्यमस्ति। परिच्छिन्नः पदार्थः सर्वत्र वर्तते इति कथनापेक्षया सर्वत्र विद्यमानः पदार्थः सर्वत्र वर्तते खलु, तर्हि अत्रापि वर्तते, तत्रापि वर्तते, सर्वत्रापि वर्तते, तर्हि अत्र वर्तते इति निर्देशस्तु उचिततरः भवति इत्युच्यते। तदेव भाष्यं, न तावत् परिच्छिन्नदेशस्य सर्वगतत्वव्यपदेशः कथमपि उपपद्यते। परिच्छिन्नः कश्चित् पदार्थः सर्वगतः इति व्यवहारः लोके न भवति, परन्तु सर्वगतस्य तु सर्वदेशेषु विद्यमानत्वात् परिच्छिन्नदेशत्वव्यपदेशः कयाचिदपेक्षया सम्भवति। उदाहरणं, यथा समस्तवसुधाधिपतिरपि हि सन् अयोध्यापतिः इति व्यपदिश्यते। भगवान् श्रीरामचन्द्रः वस्तुगत्या
स्वेन रूपेण समस्तवसुधाधिपतिः सर्वान्तर्यामी परमात्मा एव। सर्वान्तर्यामी परमात्मा एव भगवान् श्रीरामचन्द्रः इति स्थितेपि कयाचित् अपेक्षया अयम् अयोध्यापतिः इति व्यपदिश्यते। इति समस्तवसुधाधिपतिरपि सन् अयोध्यापतिः इति व्यपदिश्यते। कुतः विशिष्य अयोध्यायां तस्य शरीरादि परिग्रहः जातः इति कृत्वा कया तर्हि अत्रापि तद्वदेव सर्वगतस्य परमात्मनः हृदयायतनत्वव्यपदेशस्तु सम्भवति। हृदयायतनस्य जीवस्य परिच्छिन्नत्वेन प्रतीयमानस्य सर्वगतत्वव्यवहारस्तु स्वारसिको न भवति इति। कथमपि न भवति इति न, तदपेक्षया इदं स्वारसिकं भवति इति तात्पर्यं। तावदेव। तर्हि वक्तव्यं दृष्टान्तेऽपि अन्तर्यामित्वेन रूपेण रामचन्द्रः सर्वाधिपतिः इति वक्तव्यमिति नास्ति खलु। श्रीरामस्य एवं तर्हि रूपभेदं स्वीकृत्य न वक्तव्यम् एवं तदेव एवं तर्हि सम्यक्। तर्हि तस्य अनावृतचैतन्यरूपत्वेन परमात्मरूपत्वेन रामचन्द्ररूपेण नटवद्व्यवहारः इति खलु सिद्धान्तलेशसङ्ग्रहे उक्तम्। तर्हि समस्तवसुधाधिपतिरपि अयोध्यापतिः इत्युच्यते। एवं श्रीरामः एव श्रीरामत्वेनैव रूपेण समस्तवसुधाधिपतिर्भवति सः। भवति रामत्वं नाम किं भवति? काल्पनिकशरीरं खलु तत्। तदेव दार्ष्टान्तिकेऽपि अस्माभिः एवमेव योच्यते। सर्वात्मकत्वेन रूपेण सर्वगतत्वं सर्वात्मकत्वादेव परिच्छिन्नदेशगतत्वमपि इति एवं खलु। जीवपक्षे किं भवति? तस्य सर्वात्मकत्वम् इदानीं जीवद्दशायां न अभिव्यक्तम्। स्वस्य कृते न अभिव्यक्तं किल। यद्यपि तेन रूपेण सोऽपि सर्वव्यापी वा सर्वात्मको वा भवेत् जीवोऽपि, परन्तु जीवद्दशायां तस्य सर्वात्मकत्वं वा सर्वव्यापित्वं वा न अभिव्यक्तं, किन्तु अन्तःकरणपरिच्छिन्नप्रदेशत्वमेव अभिव्यक्तं वर्तते मां प्रति इति कृत्वा अहं सर्वात्मकः इति मम व्यवहारस्तु स्वारसिको न भवति। दैवेन रूपेण स्थितस्य मम अहं सर्वात्मकः इति व्यवहारः स्वारसिको न भवति। परमात्मनस्तु अयोध्यापतिः इति व्यवहारः कथं स्वारसिकः इत्युक्ते यदा सः अयोध्यापतित्वं यदा तस्य व्यवह्रियते तस्यां दशायामपि अनावृतत्वात् सर्वात्मकत्वं तस्य अभिव्यक्तमेव तं प्रति, अन्यं प्रति न। तं प्रति अनावृतचैतन्यरूपत्वं स्वीकृत्य उच्यते इदम्। श्रीकृष्णो वा श्रीरामचन्द्रो वा तत्र यदि अवतारमूर्तिः इति यदा स्वीक्रियते तर्हि तस्य अनावृतचैतन्यरूपत्वं वक्तव्यं, तं प्रति तस्य स्वरूपम् आवृतं न इति वक्तव्यं। व्यवहारस्तु नटवद्व्यवहारः इति योजनीयं। तं प्रति स्वस्य सर्वात्मकत्वं वा सर्वव्यापित्वं वा न अभिभूतम् इति तदभिप्रायेण अयं दृष्टान्तः तावदेव इति। तर्हि अत्रापि सर्वगतस्य सर्वान्तर्यामिणः परमेश्वरस्य हृदयायतनत्वव्यपदेशः कयाचिदपेक्षया उपपद्यते इत्युक्तं। तर्हि पृच्छति कया पुनरपेक्षया सर्वगतः सन् ईश्वरः अर्धगौकाः अणीयांश्च व्यपदिश्यते इति। तत्र उच्यते निचाय्यत्वात् एवमिति ब्रूमः। निचाय्यत्वात् इत्येकम् अप्रसिद्धं पदं। निचाय्यत्वात्, निचाय्यः इति शब्दस्य कः अर्थः उच्यते? निचाय्यत्वादेवमिति ब्रूमः। एवम् उपास्यत्वमिति। एवम् अनीयस्त्वादिगुणगणोपेतः ईश्वरस्तत्र हृदयपुण्डरीके निचाय्यः द्रष्टव्यः उपदिश्यते। निचाय्यत्वं द्रष्टव्यत्वम् इति। अयं द्रष्टव्यः अनीयस्त्वादिगुणोपेतः ईश्वरः तत्र हृदयपुण्डरीके निचाय्यत्वेन द्रष्टव्यः। निचाय्यः द्रष्टव्यः उपदिश्यते। निचाय्यत्वेन द्रष्टव्यः न, निचाय्यः इत्युक्ते द्रष्टव्यः इत्यर्थः। निचाय्यत्वेन उपदिश्यते, द्रष्टव्यत्वेन उपदिश्यते। यथा शालग्रामे हरिः द्रष्टव्यत्वेन उपदिश्यते, परिच्छिन्नायतनत्वेन उपास्यत्वेन उपदिश्यते। तत्र अस्य बुद्धिविज्ञानं ग्राहकं। बुद्धिविज्ञानं नाम बुद्धिपूर्वकम् इदम् उपासनं कर्तव्यम् इति किल उपदेशः। तस्मात् एवं गुणविशिष्टत्वेन तस्य दृष्टिः कर्तव्या इति लभ्यते। सर्वगतः
ईश्वरस्तत्र उपास्यमानः प्रसीदति अदृष्टद्वारा प्रसीदति सर्वगतोऽपि ईश्वरः तत्र उपास्यमानः प्रसीदति कथं ज्ञायते एतादृश श्रुतिबलादेव ज्ञायते सः कुत्र उपास्यः कथम् उपास्यः इति यथा वेदवाक्येन निर्दिश्यते तथा कर्तव्यमित्येव एवञ्च अर्भकौकस्त्वात् तद्व्यपदेशाच्च नेति चेन्न निचाय्यत्वात् इति पर्यन्तानि सूत्राक्षराणि व्याख्यातानि इतः परं व्योमवच्च इत्यस्ति एवं व्योमवच्च एतद् द्रष्टव्यं दृष्टान्तो दीयते यथा सर्वगतमपि सद्व्योम सूची पाशाद्यपेक्षया अर्भकौकः अनीयश्च व्यपदिश्यते सूच्याकाशं आशाकाशम् इत्यादि रूपेण व्यपदिश्यते एवं ब्रह्मापि तदेवं निचाय्यत्वापेक्षं ब्रह्मणः अर्भकौकस्त्वम् अनीयत्वञ्च न पारमार्थिकम् उपासनापेक्षया इदमुच्यते वास्तविकं न तत्र यद् आशङ्क्यते हृदयायतनत्वात् ब्रह्मणः हृदयायतनानाञ्च प्रतिशरीरं भिन्नत्वात् भिन्नायतनानाञ्च शुकादीनाम् अनेकत्व सावयवत्व अनित्यत्वादि दोषदर्शनात् ब्रह्मणोऽपि तत्प्रसङ्गः इति तदपि परिहृतं भवति इति अनेन इदं परिहृतं भवति किम् इदं सर्वं पारमार्थिकं न किन्तु उपासनार्थं कल्पितम् इति किमर्थम् इदानीम् उक्तम् इत्युक्ते व्योमवच्च द्रष्टव्यम् इत्युक्तं किल सः च दृष्टान्तः किमर्थं दीयते पारमार्थिकं न इति सूचनार्थम् इति व्योमवच्च इत्ययं दृष्टान्तः सूत्रकारेण उपादीयते किमर्थम् उपादीयते इत्युक्ते एतत् सर्वम् उपासनार्थं कल्पितं वास्तविकं न इति सूचनाय तत्सूचनं कुत्र उपयुज्यते इत्युक्ते अस्याः शङ्कायाः परिहारार्थम् उपयुज्यते यदि इदं हृदयायतनत्वं परमात्मनः पारमार्थिकं स्यात् तर्हि किं भवति प्रतिशरीरं भिन्नत्वं वक्तव्यं भवति भिन्नायतनानां शुकादीनां शुकादयः पक्षिविशेषाः यदा भिन्नायतनाः दृश्यन्ते भिन्नभिन्नेषु नीडेषु यदा दृश्यन्ते तदानीं तेषां भिन्नत्वम् अवश्यं स्वीक्रियते सावयवत्वम् अनित्यत्वम् इत्येवं प्रसज्येत परमात्मनोऽपि तन्माभूत् इत्येतदर्थम् एतत् सर्वं हृदयायतनत्वादिकं तस्य पारमार्थिकं न इत्यवश्यं स्वीकर्तव्यम् अतः च पूर्वोक्तदोषाः परिहृताः भवन्ति एतद्दोषपरिहारार्थमेव सूत्रकारैः व्योमवच्च इति दृष्टान्तो दर्शितः इति भाष्याभिप्रायः अग्रे संभोगप्राप्तिरिति चेन्न वैशेष्यात् इदमपि अनेन सूत्रेण सूचितमेव व्योमदृष्टान्तेन सूचित एव अयं विषयः पुनः सूत्रान्तरेण व्याख्यायते व्योमवत् सर्वगतस्य ब्रह्मणः सर्वप्राणिहृदयसम्बन्धात् चिद्रूपतया च शरीरादविशिष्टत्वात् सुखदुःखादिसम्भोगोऽप्यविशिष्टः प्रसज्येत एकत्वाच्च तत्र व्योमवत् दृष्टान्तं श्रुत्वा कश्चित् मन्दः पूर्वपक्षी पुनः एकां शङ्काम् उत्थापयति सिद्धान्ती किं करोति तेनैव दृष्टान्तेन तदीयां शङ्कां परिहरति इत्येवम् अत्र व्यवहारः अत्र शङ्का का भवति सम्भोगप्राप्तिरिति चेत् इति सम्भोगप्राप्तिः भोगप्राप्तिः सुखदुःखादि अनुभवः परमात्मनः अपि स्यात् परमात्मनोऽपि संसारित्वं स्यादिति आशङ्कायाः अभिप्रायः सम्भोगप्राप्तिरिति चेत् पश्यन्तु व्योमवत् सर्वगतस्य ब्रह्मणः सर्वप्राणिहृदयसम्बन्धात् सर्वप्राणिनां हृदयेन सह परमात्मनः सम्बन्धो भवति चिद्रूपतया च शारीराद् अविशिष्टत्वाच्च अंशद्वयं चिद्रूपतया जीव ऐक्यञ्च वर्तते शारीराद् अविशिष्टत्वात् शारीर एव परमात्मा चिद्रूपेण शारीर एव परमात्मा इति शारीराद् अविशिष्टत्वाच्च सुखदुःखादिसम्भोगोऽपि अविशिष्टः प्रसज्येत जैवं यत् सुखदुःखादिकं तत् परमात्मनोऽपि स्यात् एकत्वाच्च नहि परस्मादन्यः परस्मादात्मनः अन्यः कश्चित् आत्मा संसारी विद्यते नान्योतोऽस्ति विज्ञाता इत्यादि श्रुतिभ्यः तस्मात् परमात्मैव तस्मात् परस्यैव संसारभोगप्राप्तिरिति चेत्
यदा जीवब्रह्म ऐक्यञ्च सिद्धान्ते अङ्गीक्रियते तर्हि जीवस्य यः संसारः सः तदभिन्नस्य परमात्मनोऽपि प्रसज्येत। एतत् सर्वम् इदानीम् अस्य शरीरस्य अस्य अधिकरणस्य मुख्यः विचारो न, सः विषयः समाप्तः, अयं शेषविचारः इति वक्तव्यम्। तदानीम् उच्यते न वैशेष्यात्, संभोगप्राप्तिः इति चेन्न वैशेष्यात्, न तावत् सर्वप्राणिहृदयसम्बन्धात् शरीरवत् ब्रह्मणः संभोगप्रसङ्गः वैशेष्यात् इति। अत्र सम्बन्धमात्रेण अंशद्वयम् उक्तम्। सर्वप्राणिहृदयसम्बन्धो वर्तते इति कृत्वा जीवस्य सुखदुःखादिकं परमात्मनः स्यात् इत्येकम् आपादनं। द्वितीयम् आपादनं सम्बन्धमात्रं न, वस्तुगत्या स्वेन रूपेण जीव एव सः जीवपरमात्मनोः ऐक्यं चिद्रूपेण ऐक्यात् विशिष्टरूपेण सम्बन्धात् अंशद्वयम् उक्तम्। विशिष्टरूपेण परमात्मनः सर्वप्राणिसम्बन्धो वर्तते इति कृत्वा जीवीय सुखदुःखादिकं परमात्मनः स्यात् एकम् आपादनम्। अपरम् आपादनं चिन्मात्रेण रूपेण जीवेन सह अत्यन्तम् ऐक्यात् चिन्मात्रं रूपमादाय जीवीय सुखदुःखादिकं परमात्मनोऽपि स्यात् इत्येवं जीवीय सुखदुःखादिकं परमात्मनः स्यात् इति युक्तिद्वयेन आपादनं कृतमस्ति। तदिदानीं परिहर्तव्यं न वैशेष्यात्। प्रथमतः विशिष्टरूपेण सम्बन्धमादाय भिन्नत्वेपि सम्बन्धमादाय सम्बन्धित्वमात्रमादाय या आपत्तिः दत्ता तस्य परिहारः क्रियते वैशेष्यादिति। अर्थः कः इत्युक्ते विशेषो हि भवति शारीरपरमेश्वरयोः इति। यद्यपि सम्बन्धो वर्तते तथापि कश्चन विशेषो वर्तते, येन विशेषेण भवदुक्त आपत्तिः अत्र न घटते इति। कः विशेषः उच्यते? एकः कर्ता भोक्ता सर्वधर्मसाधनः धर्माधर्मसाधनः सुखदुःखादिमाश्च एकस्तद्विपरीतः अपहतपाप्मत्वादिगुणः एतस्मात् अनयोर्विशेषात् एकस्य भोगो नेतरस्य इति। किं भवति? ततो गत्वा कः विशेषः उक्तः? एकस्य कर्मफलं वर्तते, अन्यस्य कर्मफलं नास्ति इति। कर्मफलसम्बन्धित्वेन रूपेण एकः व्यवह्रियते, अपरस्तु तत् शून्यत्वेन व्यवह्रियते श्रुत्या। एवञ्च जीवपरमात्मनोः विशिष्टरूपेण यदा भेदः स्वीक्रियते तदानीं श्रुतिः कथं व्यवहरति? जीवो नाम यः वर्तते सः पुण्यापुण्यवान् तत्कृतभोगवांश्च भवति। परमात्मा तु पुण्यापुण्यशून्य इति कृत्वा अनेनैव विशेषेण पुण्यापुण्यशून्यत्वादेव सम्बन्धमात्रेण यद्यपि सम्बन्धित्वमस्ति तथापि पुण्यापुण्यशून्यत्वात् जीवीय सुखदुःखादिकं परमात्मनो न भवति। तावदेव। जीवसम्बन्धिनः अनेके पदार्थाः वर्तन्ते। शरीरे प्रविष्टाः अन्येपि जीवाः भवन्ति किल। अन्येपि केचन पदार्थाः, अनेके पदार्थाः, अन्ये जीवाः चेतनाः शरीरे, अस्माकं शरीरे कीटाः अपि प्रविष्टाः वर्तन्ते। अस्मदीयसुखदुःखाद्यनुभवः तेषां भवति वा? न भवति। शरीरे सम्बन्धो वर्तते इत्येतावन्मात्रेण तेषां तत्र अस्मदीयसुखदुःखाद्यनुभवः अस्मच्छरीरे प्रविष्टानां कृमिकीटादीनां यथा नास्ति। न्यायस्तु समानः। कुतः? अस्मदीयं कर्म धर्म पुण्यपापादिकं तयोः नास्ति। तद्वदेव परमात्मा अपि नियामकत्वेन अस्माकं शरीरे प्रविष्टः चेतनः, परन्तु अस्मदीयं पुण्यपापादिकं तस्य नास्ति इति कृत्वा अस्मदीयसुखदुःखाद्यनुभवः तस्य प्रसज्यते इति आपादयितुं न शक्यते इति खण्डनस्य आशयः। यदि च सन्निधानमात्रेण वस्तुशक्तिम् अनाश्रित्य कार्यसम्बन्धः अभ्युपगम्येत आकाशादीनामपि दाहादिप्रसङ्गः इति मया उक्तं किल। आकाशदृष्टान्तेनैव इदमपि परिहृतं वस्तुगत्या। आकाशस्य सर्वसम्बन्धो वर्तते, परन्तु तत्र अग्निसम्बन्धेन पटस्य दाहो भवति। यदा पटस्य दाहः अग्निसम्बन्धेन भवति, अयञ्च अग्निसम्बन्धः आकाशस्यापि वर्तते, परन्तु आकाशस्य दाहो न भवति। कुतः? दाह्यत्वयोग्यत्वाभावात्। तद्वदेव इदं योजनीयं।
सन्निधानमात्रेण आपादनं कर्तुं न शक्यते इति च सन्निधानमात्रेण वस्तुशक्तिमनाश्रित्य कार्यसम्बन्धः अभ्युपगम्येत आकाशादीनामपि दाहादिप्रसङ्गः स्यात्। सर्वगत अनेकात्मत्ववादिनामपि समावेतौ चोद्यपरिहारौ। तत्र अनेके आत्मानः सन्ति सर्वगताः इति पक्षः नैयायिकादीनां। तेषां पक्षेपि इदं चोद्यं वर्तते। नैयायिकपक्षे जीवात्मा सर्वगतः, परमात्मापि सर्वगतः। तर्हि सर्वगतानाम् एतेषां जीवात्मनां परस्परसुखदुःखाद्यनुसन्धानप्रसङ्गः, परमात्मनोऽपि तत्प्रसङ्गः इत्येतत् चोद्यं तेषामपि अस्ति। तैरपि इत्थमेव परिहर्तव्यम्। एवञ्च समानौ चोद्यपरिहारौ इति। इदानीं द्वितीयस्य प्रश्नस्य समाधानं। द्वितीयः प्रश्नः आसीत्, जीवस्य परमात्मनश्च स्वरूपेण ऐक्यं सिद्धान्ते अङ्गीकृतमस्ति। तर्हि अत एव जीवीयसंसारानुभवः परमात्मनोऽपि स्यात्। यतः जीवस्य यत् पारमार्थिकं स्वरूपं तदेव जीवनियन्तुः अन्तर्यामिणः अपि पारमार्थिकं स्वरूपम् इति पारमार्थिकस्य स्वरूपस्य ऐक्यात् जीवीयः भोगः परमात्मनोऽपि स्यात् इति आपादनस्य आशयः आसीत्। तस्य खण्डनं क्रियते। यदपि एकत्वात् ब्रह्मणः आत्मान्तराभावात् शारीरस्य भोगेन ब्रह्मणोऽपि भोगप्रसङ्गः इति अत्र वदामः। इदं तावत् देवानां प्रियः प्रष्टव्यः। देवानां प्रियः मूर्खः। अयं मूर्खस्य प्रश्नः इत्येव। किमर्थमित्युक्ते यदा भेदव्यवहारं कृत्वा यदा व्यवस्था क्रियते तदा अभेदाभिप्रायमादाय आपादनमेव न कर्तुं युक्तम्। अभेदशास्त्रं किं बोधयति इत्यनालोच्य भवान् आपादयति इति। अभेदशास्त्रं किं बोधयति? स्वरूप ऐक्यं यदा बोधयति तदानीं संसारस्य मिथ्यात्वमादाय संसारमेव तिरोधाय ऐक्यं बोधयति। तिरोहितसंसारस्यैव ऐक्यं च ऐक्यं च स्वीक्रियते, संसारश्च स्वीक्रियते एतद् न भवति। मिश्रीकृत्य भवान् पृच्छति इति सिद्धान्ती उपहसति। ऐक्यशास्त्रं यदि ऐक्यशास्त्रेण उक्तः सिद्धान्तः यदा बुध्यते ततः परं संसार एव नास्ति। ज्ञायते खलु? ऐक्यशास्त्रेण यद् उपदिष्टं तच्च मया अवगतं, संसारश्च मम वर्तते इति एतुं न शक्यते। ऐक्यशास्त्रस्य अर्थः अवगतश्चेत् ततः परं संसार एव नास्ति इति कृत्वा सांसारिकभोगस्य अत्र आपादनम् इत्येतत् न सम्भवति। तदेव अत्रापि उच्यते। अत्र वदामः इदं तावत् देवानां प्रियप्रष्टव्यः। कथमयं देवानां प्रियः इत्येव वक्तव्यम्। एवं पदद्वयमेव वक्तव्यं रूढं तत्। यौगिकं न, रूढं तत् पदद्वयमेव। देवप्रियः इत्युक्ते अयमर्थो न लभ्यते। ज्ञायते खलु? समासं कृत्वा उच्यते चेत् मूढ इत्यर्थो नास्ति। तर्हि पदद्वयम् इति कथं भवति? देवानां प्रियः तर्हि पृथक् पृथक् शक्तिरस्ति वा? पृथक् पृथक् देवानां प्रियः इति समुदायस्य एवं रूढि। देवानां प्रियः इत्यस्याः अनुपूर्व्याः मूढ इत्यर्थे रूढि। एवमेव वक्तव्यम्, अन्या गतिर् नास्ति। इदानीं पदे एव शक्तिः वक्तव्या, वाक्ये शक्तिः वक्तुं न शक्यते। एवम् एतादृशस्थले तथा कल्पनीयं। पदद्वयं मिलित्वा आनुपूर्व्यां तादृश आनुपूर्व्यवच्छिन्ने रूढि कल्पनीया। अस्तु, तस्य विचारः अन्यत्र भवेत्। कथमिति उक्तनीयम्। अत्र वदामः इदं तावत् देवानां प्रियप्रष्टव्यः। कथमयं त्वया आत्मान्तराभावो अध्यवसितः इति। अत्र एक एव आत्मा, आत्मैक्यसिद्धान्तः कथं त्वया अवगतः? आत्मैक्यं खलु भवतां सिद्धान्तः इति पृच्छति पूर्वपक्षी। सत्यम्, अयं सिद्धान्तः कथं त्वया अवगतः, कुत्र अवगतः इति। तत्त्वमसि अहं ब्रह्मास्मि, नान्योतोऽस्ति द्रष्टा, अनान्योतोऽस्ति विज्ञाता इत्यादि शास्त्रेभ्यः, एतादृशशास्त्रेभ्यः अवगतम्। अर्धचरदीयं न कर्तव्यम्।
कुतः शास्त्रञ्च तत्त्वमसि इत्यपहतपात्मत्वादिविशेषणं ब्रह्म शारीरस्य आत्मत्वेन उपदिशत् शारीरस्यैव तावद् उपभोक्तृत्वं वारयति। पश्यन्तु, जीवः परमात्मैव किल इत्युक्ते किं? संसारस्य भोक्ता यो जीवः सः परमात्मा। संसारस्य भोक्ता जीवः संसारभोक्तृत्वविशिष्टरूपेण परमात्मा इति शास्त्रस्य अर्थो वा? नास्ति किल? सांसारिकसुखदुःखादिभोक्तृत्वविशिष्टरूपेण जीवः परमात्मा इति शास्त्रार्थो वा? नास्ति। किन्तु अपहतसंसारस्यैव जीवस्य परमात्मा ऐक्यम् उपदिशति शास्त्रम्। तस्मात् शास्त्रार्थं स्वीकृत्य ततः परं यदि भवता एवम् आपादयितुं शक्येत, यदि संसारभोक्तृत्वविशिष्टस्य जीवस्य परमात्मैक्यं तत्त्वमसि वाक्येन उक्तं स्यात्, तर्हि तत्त्वमसि वाक्येन उक्तम् ऐक्यं च अवगतं, संसारभोक्तृत्वविशिष्टश्च सः भवति, तर्हि संसारभोगः परमात्मनोऽपि कुतो न स्यात् इति भवता प्रष्टुं शक्यते। परन्तु तत्र तथा शास्त्राभिप्रायो नास्ति किल इति वदति। शास्त्रञ्च तत्त्वमसि इति अपहतपात्मत्वादिविशेषणं ब्रह्म इत्युक्ते संसारवर्जितं ब्रह्म स्वरूपं शारीरात्मत्वेन उपदिशत् शारीरस्यैव तावद् उपभोक्तृत्वं वारयति। संसारमेव वारयितुम् अयम् उपदेशः प्रवर्तते। कुतस्तदुपभोगेन ब्रह्मणः उपभोगप्रसङ्गः। यदा जीवब्रह्म ऐक्यं जातम् अवगतं, तर्हि ततः परं संसारे एव नास्ति इति स्थितिर्भवति। अथ अगृहीतं शारीरस्य ब्रह्मणा एकत्वं, तदा मिथ्याज्ञाननिमित्तः शारीरस्य उपभोगः। यदा इदं न गृहीतं, संसारदशा एव अनुवर्तते जीवस्य, तदा मिथ्याज्ञाननिमित्तः उपभोगः वर्तते। न तेन परमार्थरूपस्य ब्रह्मणः संस्पर्शः। न हि बालैः तलमलिनता आदिभिर्व्योम्नि विकल्प्यमाने आरोप्यमाणे तलमलिनतादिविशिष्टमेव परमार्थो व्योम भवति न भवति इति। तदाह न वैशेष्यादिति सूत्रघटकं पदम् अत्रापि योजनीयं। न वैशेष्यादिति न च इत्युक्ते एकत्वम् अन्याभिप्रायेण उच्यते, तत्र विशेषो वर्तते इति। जीवपरमात्मनोः एकत्वं संसार अविशिष्टरूपेण उच्यते। संसारविशिष्टरूपेण च उपासनादि व्यवहारो भवति। उपास्य उपासकादि भेदव्यपदेशो भवति, भोक्तृत्वादिव्यपदेशो भवति इति। तदा न वैशेष्यादिति न एकत्वेपि शारीरस्य उपभोगेन ब्रह्मणः उपभोगप्रसङ्गः। कुतः? वैशेष्यात् सूत्रस्थं पदं पुनः अत्रापि योजयति। विशेषो हि भवति मिथ्याज्ञानसम्यक्ज्ञानयोर्विशेषो भवति। अत्रापि उक्तं किल, विद्याविद्योरन्यत्वेन उपपत्तेः इति। गीताभाष्ये क्षेत्रज्ञं चापि मां विद्धि इत्यत्र विद्याविद्योरन्यत्वेन उपपत्तेः तद्वदेव मिथ्याज्ञानसम्यक्ज्ञानयोः विशेषो वर्तते। मिथ्याज्ञानकल्पितः उपभोगः, सम्यक्ज्ञानकल्पितः सम्यक्ज्ञानदृष्टम् एकत्वं, न च मिथ्याज्ञानकल्पितेन उपभोगेन सम्यक्ज्ञानदृष्टं वस्तु संस्पृश्यते। तस्मान्न उपभोगगन्धोऽपि शक्यः ईश्वरस्य कल्पयितुम् इति अधिकरणं समाप्तम्। ओम।